शिव केशादिपादांत वर्णनस्तोत्रम्। देयासु मूर्ध्निराजत्सरससुरसरित् पारपर्यन्त निर्यत् प्रांशुस्तम्भाः पिशङ्गास्तुलितपरिणता रक्तशालीलतावः। दुर्वारापत्तिगरतश्रितनिखिलजनोत्तारणे रज्जुभूताः घोरा घोरवीरुहाली दहनशिखिशिखाः शर्मशार्वाः कपरदाः कुर्वन्निर्वाणमार्गप्रगमपरिलसत् रूप्यसोपानशङ्काम् शकरारीणां पुराणां त्रयविजयकृतस्पष्टरेखाय माणम्। अव्यादव्याजमुच्चैरलिक हिमधराधित्यकान्तस्त्रिधोद्यत् जाह्नव्याभं रुडानीकमितुरुडुपरुक् पाण्डरं वस्त्रिपुण्ड्रम्। क्रुध्यद् गौरीप्रसादानतिसमय पदाङ्गुष्ठसङ्क्रान्तलाक्षा बिन्दुस्पर्धीस्मरारे स्फटिक मणिदृशन्मग्नमाणिक्य शोभम्। मूर्ध्न्युद्यद्दिव्यसिन्धोः पतितशफरिका कारिवोमास्तकंस्तात् अस्तोकापत्तिकृत्यै हुतवः कणिका मोक्षरूक्षं सदाक्षी। भृत्यै दृग्भूतयोस्याद्यदहि महिमरुग् बिम्बयोस्निग्धवर्णो दैत्योघध्वंसशंसी स्फुट इव परिवेशावशेषो विभाति। सर्गस्थित्यन्तवृत्तिर्मयि समुपगतेतीव निर्वृत्त गर्वम्। शरवाणी भर्तुरुच्चैर् युगलमथ दधद्विभ्रमन् तद्भ्रुवोर्वः। युगमे रुकुमाब्जपिङ्गे ग्रह इव पिहिते द्राग्ययोः प्राग्दुहित्रा। शैलस्य ध्वान्तनीलाम्बररचित बृहत्कञ्चुकोऽभूत् प्रपञ्चः। तेत्रै नेत्रे पवित्रे त्रिदशवरघटा मित्रजैत्रोग्रशस्त्रे। नेत्रे नेत्रे भवेतां द्रुतमिह भवताम् इन्द्रियाश्वान् नियन्तुम्। चण्डी वक्त्रार्पणेच्छोस्तदनु भगवतः पाण्डुरुक पाण्डुगण्डत् प्रोद्यत्कण्डूं विनेतुं वितनुत इव ये रत्नकोणैर्विधृष्टिम्। चण्डारचिरमण्डलाभे सततनतजनध्वान्तखण्डान्तिशौण्डे चाण्डीशेते श्रियेस्तामधिक मवनता खण्डले कुण्डले वहा। खटवाङ्गोदग्रपाणे स्फुटविकटपुटो वक्त्ररन्ध्रप्रवेशप्रेप्सूदञ्चत् फणोरुष्वसदति
धवलाहीन्द्रशङ्कान् दधानः युष्माकङ्कम्रवक्त्राम्बुजरुहपरिलसत् कर्णिकाकारशोभः शश्वत्राणाय भूयादलमतिविमलोत्तुङ्ग कोणः स घोणः क्रुध्यत्यद्धाययोस्वान्तनुमतिलसतोर्बिम्बितान् लक्षयन्ती भरत्रे स्पर्धाति निघ्ना मुहुरितरवधू शङ्कया शैलकन्या युष्मांस्तौ शश्वदुच्चैरबहुल दशमी शरवरी शातिशुभ्रौ अव्यास्तान् दिव्यसिन्धोः कमितुरवनमल्लोकपालौ कपोलौ यो भासा भात्युपान्तस्थित इव निभृतम् कौस्तुभो द्रष्टुमिच्छन् सोऽथ स्नेहान्नितान्तं गलगत गरलं पत्युरुच्चैः पशूनां प्रोद्यत्प्रेम्णायमार्द्रा पिबति गिरिसुता सम्पदः सातिरेका लोका शोणीकृतान्ता यदधरमहसा सोधरो वो विधत्ताम् अत्यरथं राजते या वदनशशधरा दुद्गलच्चारुवाणी पीयूषाम्भः प्रवाह प्रसर परिलसत् फेन बिन्द्वावलीव देयात्सादन्तपङ्क्तिश्चिरमिह दनुदाया ददौ वारिकस्य द्युत्या दीप्तेन्दुकुन्दच्छविरमलतरप्रोन्नताग्रा मुदं वः न्यक्कुर्वन्नुर्वराभृन्निभघनसमयोद्धृष्टमेघौग घोषम् स्फूर्जद्वार्ध्युत्थितोरुध्वनितमपि परब्रह्म भूतो गभीरः सुव्यक्तो व्यक्तमूर्तेः प्रकटितकरणः प्राणनाथस्य सत्याः प्रीत्या वः संविदध्यात्फलविकलमलं जनमनाथः सनादः भासा यस्य त्रिलोकी लसति परिलसत्फेन बिन्द्वरेण वान्तर व्यामगने वाति गौरस्तुलितसुरसरिद् वारिपूरप्रसारः पीनात्मादन्तभाभिर्भृशमः हहकारातिभीमः सदेष्टाम् पुष्टान्तुष्टिं कृशीष्टस्फुटमिह भवता मट्टहासोष्ट मूर्तेः सद्यो जाताख्यमाप्यं यदु विमलमुदगवरति यदवामदेवम् नाम्ना हेम्ना सदृक्षं जलदनिभ मघोराह्वयं दक्षिणं यत् यद्बालार्कप्रभं तत्पुरुषनिगदिदं पूर्वमीशानसंज्ञं यद्दिव्यन्तानि शम्भोर्भवदभिलषितं पञ्चदद्युर्मुखानि आत्मप्रेम्णो भवान्या स्वयमिव रचिता सादरं सांवनन्या मश्यातिस्रसुनीलाञ्जननिभगलरेखा समा भ
भान्ति यस्याम् आकल्पानल्पभासा भृशरुचिरतरा कम्बुकल्पाम्बिकायाः पत्युस्सात्यन्तमन्तर विलसतु सततं मन्थरा कन्धरावहा वक्त्रेन्दोर्दन्तलक्ष्म्याश्चिरमधरमहा कौस्तुभस्याप्युपान्ते सोत्थानां प्रार्थयन्यस्थितिमचलभुवे वारयन्त्यै निवेशम् प्रायुङ्क्ते वाशिषो यः प्रतिपदममृतत्वे स्थितः कालशत्रोः कालं कुर्वन् गलं वो हृदय मयमलं क्षालयेत्कालकूटः प्रौढप्रेमाकुलाय दृढतरपरिरम्भेषु परवेन्दुमुख्याः पार्वत्याश्चारुचामीकरवलयपदैरङ्कितं कान्तिशाली रङ्गन्दागाङ्गदाढ्यं सततमविहितं कर्मनिर्मूलयेत्तत् दोर्मूलन्निर्मलं यदृधि दुरितमपास्यार्जितं धूर्जटेरवहा कण्ठाश्लेषार्थमाप्ता दिव इव कमितुः स्वर्ग सिन्धोः प्रवाहाः क्रान्त्यै संसार सिन्धोस्फटिकमणि महासङ्क्रमाकार दीर्घाः तिर्यक् विष्कम्भभूतास्त्रिभुवन वसतेर्भिन्न दैत्येभ देहा वाहावस्ता हरस्य द्रुतमिह निवहानंहसां संहरन्तु वक्षो दक्षद्विशोलं स्मरभरविनमद्दक्षजा क्षीणवक्षो जान्तरनिक्षिप्तशुम्भन्मलयजमिलितोद्भासि भस्मोक्षितं यत् क्षिप्रं तद्रूक्षचक्षुश्रुतिगणफणरत्नौग भाभीक्षणशोभम् युष्माकं शश्वदेन स्फटिकमणिशिला मण्डलाभं क्षिणोतु मुक्ता मुक्ते विचित्रा कुलवलिलहरी जालशालिन्यवाञ्चन् नाभ्यावरते विलोलद्भुजगवरयुते कालशत्रोर्विशाले युष्मच्चित्तत्रिधामा प्रतिनवरुचिरे मन्दिरे कान्तिलक्ष्म्याः श्वेतांशीतांशुगौरे चिरतरमुदरक्षीरसिन्धौ सलीलम् वैयाघ्री यत्र कृत्ति स्फुरति हिमगिरेर्विस्तृतोपत्यन्कान्तः सान्द्रावश्याय मिश्रा परित इव वृता नीलजीमूतमाला आबद्धा हीन्द्रकाञ्ची गुणमतिपृथुलं शैलजाक्रीडभूमी स्तदवो निःश्रेयसेस्याज्जघनमतिघनं बालशीतांशुमौलेः पुष्टावष्टम्भभूतौ पृथुतर जघनस्यापि नित्यं त्रिलोक्याः
सम्यग वृत्तौ सुरेन्द्र द्विरदवरकरोदारकान्तिं दधानौ सारावूरूपुरारेः प्रसभमरिघटाघस्मरौ भस्मशुभ्रौ भक्तैरत्यार्द्रचित्तैरधिकमवनतौ वाञ्छितं वो विधत्ताम् आनन्दायेन्दुकान्तोपलरचितसमुद्गायिते ये मुनीनाम् चित्तादर्शं निधातुं विदधति चरणे ताण्डवाकुञ्चनानि काञ्चीभोगीन्द्रमूर्ध्नां प्रतिमुहुरुपधानायमाने क्षणन्ते कान्ते स्यामन्तकारेर्द्युतिविजितसुधा भानुनी जानुनी वः मञ्जीरीभूतभोगि प्रवरगणफणामण्डलान्तर नितान्त व्यादीर्घानर्घरत्नद्युति किसलयिते स्तूयमानेद्यु सद्भिः बिभ्रत्यौ विभ्रमं वः स्फटिकमणिबृहद्दण्डवद् भासिते ये जङ्घे शङ्खेन्दुशुभ्रे भृशमिह भवतां मानसे शूलपाणेः अस्तोकस्तोमशस्त्रैरपचितिममलां भूरिभावोपहारैः कुर्वद्भिः सर्वदोच्चैः सततमभिवृतौ ब्रह्मविद्देवलाद्यैः सम्यक् सम्पूज्यमाना विहृदि सरसीवा निशंयुष्मदीये शर्वस्य क्रीडतान्तौ प्रपदवर बृहत् कच्छपावच्छभासौ या स्वस्यैकांशपातादतिबहल गलद्रक्तवक्त्रं प्रणुन्न प्राणं प्राक्रोशयन् प्राङ् निजमचलवरं चालयन्तं दशास्यम् प्राङ्गुल्यो दिशन्तु द्रुतमयुगदृशः कलमषप्लोषकल्याः कल्याणं फुल्लमाल्यप्रकरविलसिताः वः प्रणद्धा हि वल्यः प्रव्व प्राचीनबर्हिः प्रमुखसुरवर प्रस्फुरन् मौलिसक्तज्यायो रत्नोत्करोऽस्त्रैरवि रतममला भूरि नीराजिताया प्रोदग्राग्रा प्रदेयात्ततिरिव रुचिरा तारकाणान्नितान्तम् नीलग्रीवस्य पादाम्बुरुह विलसिता सा नखाली सुखं वः सत्या सत्याननेन्दावपि सविधगते ये विकासं दधाते स्वान्ते स्वान्ते लभन्ते श्रियमिह सरसि वामराये दधानाः लोलन् लोलम्बकानाङ्कुलमिव सुधियां सेवते ये सदास्ताम् भूत्यै भूत्यैण पाणेर्विमलतररुचस्ते पदाम्भोरुहेवः येषां रागादिदोषाक्षतमतियतयो यान्ति मुक्तिं प्रसादात् ये वा नम्रात्ममूर्तिद्युसदृशि परिषन्
मूर्ध्नि शेषायमानाः। श्रीकण्ठस्यारुणोद्य चरण सरसि जप्रोत्थितास्ते भवाख्यात् पारावाराचिरं वो दुरितहति कृतस्तारयेयु परागाः। भूम्ना यस्यास्तसीम्ना भुवनमनुसृतं यत्परं धाम धाम्नां साम्ना माम्नाय तत्वं यदपि च परमं यद् गुणातीतमाद्यम्। यच्चां होरुन्निरीहं गहन मिति मुहुः प्राहुरुच्चैर्महान्तो माहेशन्तन महो मे महितमहर हर मोह रोहन्निहन्तु। माहेशन्तन महो मे महितमहर हर मोह रोहन्निहन्तु। इति शिवकेशादि पादान्तवर्णनस्तोत्रम् सम्पूर्णम्।